श्री अयोध्या पंचकम श्री जानकी वल्लभो विजयते यायोध्या जगति तले तु मनुना वैकुंठतो ह्यानिता याचित्वा निज सृष्टि पालन परम वैकुंठनाथं प्रभुं या वै भूमितले निधाय विमला चेच्वाकवे चार्पिता सायोध्या परमात्मनो विजयते दाम्नां परां मुक्तिदा या चक्रो परिराजते च सततं वैकुंठनाथस्य वै या वै मानवलोकमेत्य सकलान् दात्री सदा वाञ्छितान् या तीर्थानि पुनाति सन्तत महो भवर्ति तीर्थोपरि सायोध्या परमात्मनो विजयते दाम्नां परा मुक्तिदा यस्यां वैष्णवसज्जनाः सुरसिकाः स्वाचारनिष्ठाः सदा लीलाधाम सुनापरूपा दयिताः श्रीरामचन्द्ररेताः यस्यां श्रीरघुवंशजः परिकरैः सार्धं सदा राजते सायोध्या परमात्मनो विजयते दाम्नां परा मुक्तिदा यस्यां तीर्थशतं सदा निवसति ह्यानन्ददं पावनं यस्या दर्शनलालसा मुनिवरा ध्याने रताः सर्वदा यस्या भूमिरजस्त्वजादिविबुधा वाञ्छन्ति स्वामीष्टदं सायोध्या परमात्मनो विजयते दाम्नां परा मुक्तिदा यस्यां भाति प्रमोदकाननवरं रामस्य लीलास्थलं यत्र श्रीसरिताम्बरा च सरयू रत्नाजलः शोभते ध्येया ब्रह्ममहेश विष्णु मुनिर्बिह आनन्दता सर्वदा सायोध्या परमात्मनो विजयते दाम्नां परा मुक्तिदा यः श्लोकपञ्चकमिदं मनुजः पठेत ध्यात्वा ह्यदि प्रतिदिनं रघुनाथान्वितं हित्वा बहूनि दुरितानि पुरार्जितानि प्राप्नोवभीष्टधनधर्ममतापवर्गम् इति ब्रह्मचारी श्री भागीरथं रामजी विरचितं श्री अयोध्या पंचकं सम्पूर्णम्।